శ్రీ సుబ్రహ్మణ్య భుజంగ స్తోత్రం. సదా బాలరూపాపి విఘ్నాద్రిహంత్రి మహాదంత్రి వక్త్రాపి పంచాస్యమాన్య వితీంద్రాదిమృగ్యా గణేశాభిధామే విదత్తాం శ్రియం కాపి కళ్యాణమూర్తి. న జానామి శబ్దం న జానామి చార్థం న జానామి పద్యం న జానామి గద్యం చిదేకాషడాస్యాహ్యది ద్యోతతే మే ముఖాన్నిస్సరంతే గిరశ్చాపి చిత్రం మయూరాధిరూఢం మహావాక్యగూఢం మనోహారి దేహం మహచ్చిత్తగేహం మహీదేవదేవం మహావేదభావం మహాదేవబాలం భజే లోకపాలం యదా సన్నిధానం గతా మానవామే భవాంబోధిపారం గతాస్తే తదైవ ఇతి వ్యంజయన్ సింధుతీరేయ ఆస్తే తమీడే పవిత్రం పరాశక్తిపుత్రం యథాబ్దే స్తరంగా లయం యాంతి తుంగా స్తవై పావాపదః సన్నిధౌ సేవతాం మే इति ओर्मि पङ्गीनृणां दर्शयन्तं सदा भावये हत्सरोजे गुहं तं गिरो मन्निवासे नरायेधिरूढा सदा पर्वते राजते तेधिरूढाः इति बब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्बोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनातिं हरन्तं श्रयामो गुहं तं लसस्वर्णगेहे नृणां कामदोहे सुमस्तोमसच्छन्न माणिक्यमञ्चे समुद्यसहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशं रणध्वंसके मञ्जुलेऽप्यन्तशोणे मनोहारिलावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोददां स्कन्दते पादपत्रे सुवर्णाभदिव्याम्बरैर्भासमानां क्वनात् किङ्किणीमेखला शोभमानां लसद्वेमपट्टेन विद्योत्तमानां कटिं भावये स्कन्दते दीप्यमानां पुलिन्देशकन्यागणा भोगतुङ्ग स्तनालिङ्गनासक्त काश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागं विदौ क्लुप्तदण्डान् स्वलीलादृताण्डा निरस्तैर्भुषण्डाद्विशत् कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डा सदा मे प्रचण्डान् श्रये बाहुदण्डान् सदा शारदाः षण्मुग्राङ्का यदि स्युः समुद्यन्त एवं स्थितार्चोत्समन्तात् सदा पूर्णबिम्बाः कलैकश्च हीना सदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यां स्फुरन्मन्दहासैः सहंसानि छञ्च कटाक्षाबलिभृङ्गसङ्गोज्ज्वलानि सुदास्यन्ति बिम्बाधरणी शसूनो तवालोके षण्मुखाम्बोरुहानि विशालेषु कर्णान्तदीर्घेष्वजस्रं दयस्यान्दिषु द्वादशस्वीक्षणेषु मयि षट्कटाक्षः सकृत् पातितश्चे भवेत् दयाशीलकनामहानिः सताङ्गोद्भवो मेसि जीवेति शब्दः जपन्मन्त्रमीशो मुद्रा जिघ्रते यान् जगद्वारभूयो जगन्नाथ तेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्धत्र केयूरहाराभिराम चलत्कुण्टलश्रीलसत् दण्डभागः कटोपीतवासः करे चारुशक्तिः पुरस्तान्ममास्तां पुरारेस्तनूजः इहायाहि वत्सेते हस्तान् प्रसार्य ह्यत्यादराशङ्करे मातुरङ्गात् समुत्पत्यतातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिं कुमारेशसूनो गुहस्कन्दसेना पते शक्तिपानो मयूराधिरूढ पुलिन्दात्मजागन्तभक्तातिहारिन् प्रभो तारकारे सदा रक्ष मां त्वं प्रशान्तेन्द्रिये नष्टसञ्चे विचिष्टे कफोद्वारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनार्ते तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वं कृतान्तस्य दूतेषु चण्डेषु कोपा दहच्छिद्विद्वीन्ति मा तर्जयत्सु मयूरं समारुह्य मा भैरिति त्वं पुरशक्तिपाणिर्मम याहि शीघ्रं प्रणम्या सकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृताब्दे न कार्यान्तकाले मना
प्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकः सिंहभक्त्रश्च दैत्यः ममान्तर्ह्यधिस्तं मनक्लेशमेकं न हंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वधन्यं न याचे भवद्भक्तिरोधुं सदा क्लप्तबाधं ममादिं द्रुतं नाशयो मासु त्वं यो मासु तत्त्वम् अपस्मारकृष्टच्छयार्षप्रमेह ज्वरोन्मागगुल्मादिरोगमहान्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणात्तारकारे द्रवन्ते ऋषिस्कन्दमूर्तिः श्रुतौ स्कन्दकीर्तिः मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे सन्तुलीना मम शेषभावाः मुनीनामुतोः नृणां भक्तिभाजा मभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामन्यजानामपि स्वार्थदाने गुहादेवमन्यं न जाने कलत्रं सुता बन्धुवर्गं पशुर्वा नरो वात नारी गृहे ये मदीयाः ययन्तो नमन्तः स्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगा पक्षिणो दशंका ये च दुष्टा स्तता व्याधयो बाधका ये मदङ्गे भवच्छक्तितीक्षाणग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्चशैल जनित्री पिता च स्वपुत्रापराधं सहेतन किं देवसेनाधिनाथ अहं चाति बालो भवान् लोकतातः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमश्चागतुभ्यं नमः कुक्कुटाय नमस्तिन्दवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोऽस्तु जयानन्दभूमं जयापारधामं जयामोघकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जयत्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लप्तं स्तवं यः पठेद्भक्तियुक्तो गुहं सम्प्रणम्य सपुत्रान्तकलत्रं धनं दीर्घमायुर्लभेत् स्कन्दसायुज्यमन्ते नरसः इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीसुब्रह्मण्यभुजङ्गम्।